ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं। रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुर्मगरैर्व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुर्मगरैर्व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुर्मगरैर्व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुर्मगरैर्व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुर्मगरैर्व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुर्मगरैर्व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं। पद्मासेनं समन्ताशतुमगरै व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरै व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरै व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरै व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरै व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरै व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरै व्याघृतिं वशानं। विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं। गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं। नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं। रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं। पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं। पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं। गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुर्मगरैर्व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुर्मगरैर्व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुर्मगरैर्व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुर्मगरैर्व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुर्मगरैर्व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुर्मगरैर्व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं। नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं। वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं। वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरै व्याघ्रतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरै व्याघ्रतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरै व्याघ्रतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरै व्याघ्रतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरै व्याघ्रतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरै व्याघ्रतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं। वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासेनं समन्ताशतुमगरैव्याकृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं। वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुर्मगरैर्व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगवराभीतिहस्तप्रसन्नं पद्मासीनं समन्ताशतुर्मगरैर्व्याघृतिं वशानं विश्वादं विश्ववन्दं निखिलभयहरणं पञ्चवक्त्रं त्रिनेत्रं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवाङ्गवाङ्गं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्।